हिरण्यशृङ्गं वरुणं प्रपद्ये हिरण्यशृङ्गं वरुणं प्रपद्ये हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः तीर्थं मे देहि याचितः तीर्थं मे देहि याचितः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः यन्मया भुक्तमसाधूना यन्मया भुक्तमसाधूना यन्मया भुक्तमसाधूना पापेभ्यश्च प्रतिग्रहः पापेभ्यश्च प्रतिग्रहः पापेभ्यश्च प्रतिग्रहः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा यन्मे मनसा वाचा यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं कर्मणा वा दुष्कृतं कृतं कर्मणा वा दुष्कृतं कृतं यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं यन्मे मनसा वाचा कर्मणा वा दुष्कृतं कृतं तन्न इन्द्रो वरुणो तन्न इन्द्रो वरुणो तन्न इन्द्रो वरुणो बृहस्पतिः सविता च बृहस्पतिः सविता च बृहस्पतिः सविता च तन्न इन्द्रो वरुणो बृहस्पतिः सविता च तन्न